वंदे संस्कृतमातरम्। नमस्कारः। मम नाम अमरेश अधिकारी। मम भाषा संस्कृतम्। वयं सर्वे जानीमः अस्माकं वेदेषु, उपनिषत्सु, चिकित्साशास्त्रेषु इत्यादिषु ग्रन्थेषु विद्यमानं ज्ञानं संस्कृतभाषया एव अस्ति। तत्र निहितं ज्ञानं यदा वयं ज्ञातुं शक्नुमः तदा एव भारतस्य उन्नतिः भवितुम् अर्हति। अस्माकं प्राचीनशास्त्राणि न केवलं भारतीय प्राचीनपरम्परां प्रदर्शयति, अपि तु आधुनिकशास्त्रे तस्य प्रयोगः कथं करणीयः, तस्य आधुनिकयन्त्रेषु कथम् उपयोगं कर्तुं शक्नुमः इत्यस्मिन् विषये अपि सुचारुतया वर्णनां प्रकटयति। चिकित्साशास्त्रे सुश्रुतः चरकः भवतु वा, खगोलशास्त्रे आर्यभट्टः वराहमिहिरः भवतु वा, वैदिकगणितं भवतु वा, एतेषां ग्रन्थानां यदा वयं पठामः तदा एव भारतम् आत्मनिर्भरभारतं भवितुम् अर्हति। आत्मनिर्भरभारतात् वयं समर्थभारतं प्राप्स्यामः। अतः संस्कृतभारतात् आत्मनिर्भरभारतम्, आत्मनिर्भरभारतात् समर्थभारतं। तदर्थं ज्येष्ठाः वदन्ति संस्कृतभारतं समर्थभारतं। नमस्कारः।